मात्रतया यद्भवत्यावस्थानं भवति तत्र शाश्वतोदया सामरस्य कृत शाश्वतोदया शाश्वतोदया तत्र शक्ति सदैव उदिता भवति तत्र सविकल्पत्वेन निर्विकल्पत्वेन वा शक्तेराच्छादनं न विद्यते सो उभयोः सामरस्यं यत्र भवति त्वं हि शक्तिः अधितिष्ठसि ईश्वरे तदानीं निर्विकल्पदशायां भवति शाश्वत सामरस्य उदेति सामरस्य उदेति नाम तत्र वस्तुतस्तु सामरस्यम् अत्र सामरस्यम् अपि प्रस्थानभेदेन सामरस्यम् अपि क्वचित् सामरस्यं भवति क्वचित् सामरस्यं शाश्वतं न भवति क्वचित् सामरस्यं शाश्वतं भवति तत्र शक्योर एकीभावस्य कृतः शाश्वत उदयः साधकं प्रति आविर्भावः तत्र साधकस्य साधकेन शिवयोः ऐक्यम् अविनाभावम् अनुभूयते एवम् अनया रीत्या सामरस्य कृत शाश्वतोदय शाश्वतम् अपि सामरस्यं तदानीम् उदयति नित्यापि सा जगन्मूर्ति किं वर्तते तथापि तत्समुत्पत्तिर्बहुधा श्रूयते नित्यापि सा जगन्मूर्ति चण्ड्यामपि वर्तते तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम तत् सा नित्यापि सा नित्येपि विधीयते सा नित्या शाश्वतोदितापि तत्र केवलं तस्य केनचित् का अत्र सविकल्प निर्विकल्प मंत्रात्मकत्वेन यद् भगवत्याः सविकल्पदशायां दशायाः प्राप्तिर्भवति अवतारः भवति और निर्विकल्पदशायां ये ईश्वरेण विनाभावभूता इदानीं तिष्ठति तदैव अस्य अत्र शाश्वतोदया यद्वास्य विच्छेद अन्वय एवमपि शक्यते शाश्वतोदया शाश्वतोदया चित्विषा तव चित्विषा चित्विषा इत्यस्मिन् तृतीया विभक्तिः वर्तते चित्विषा अस्मिन् चित्विषा करणे कर्ण तृतीया प्रतीयते रामस्वामी महाभाग चित्विषा चित्विषा चिति चितस् चित्तस्य त्विषा दीप्तिरूप अत्र चित्तस्य दीप्ति समस्तं पदम् इति स्वीकृतं चित्विषा सामरस्य कृत शाश्वतोदया सामरस्येन उभयोः सामरस्येन सामरस्य शाश्वतम् उदयम् अस्य तादृशी त्वं शक्तिभूता परमेश्वरे अधितिष्ठति इत्यस्य एवं विधा अस्य पदसंगतिः स्यात् एवं अपनीतवासनम् अपनीता वासना यतः सो अपनीतवासनः वासनः तमत एव निर्विकल्पं विकल्प्यमान विषयसंपर्कशून्यं ज्ञप्तिमात्रम् ईश्वरं चित्विषा चितः चित्तस्य त्विषा दीप्तिरूपा वृत्त्याधिरूह्य अधिष्ठाय सामरस्य कृत शाश्वतोदया सामरस्यस्य शिवशक्त्योरेकी भावस्य कृतः शाश्वत उदयः साधकं प्रत्याविर्भावः निर्विकल्पदशायाम् एवं पुरा उभयोः कादाचित् के विच्छेदभ्रमे साधकः तं तस्य अविनाभावं विवृशति अविनाभावं अविनाभावं तत्र अविनाभावाय यतते तत्र कुण्डलिनी जागरणादिभिः मूलचक्रम् आरभ्य सहस्रारपर्यन्तं शिवेन संयुज्य ततः पुनः भवति किन्तु समयाचारे सिद्धान्ते शिवे अधितिष्ठसि शाश्वतोदया सति एवमपि यस्य अन्वयः पदसंगतिः समीचीनं सामरस्य शाश्वतोदया सति त्वं हि ईश्वरे अधितिष्ठसि अर्थात सदैव अविनाभाव भागिनी भवति भवसि अत्र हि शब्दः प्रसिद्धौ सा च प्रसिद्धिः प्रकृते आगमिकी ग्राह्या साम्प्रतं निर्विकल्पे समाधौ शिवशक्त्योः सामरस्यम् उपादयन् शक्तिरूपां मातरं स्तौति शून्यमम्ब गगनं हि आमः
शून्यमम्ब गगनं हि यामहत् स्पन्दबीजमनिकेतमीयुषि स्पन्दबीजमनिकेतमीयुषी ईयसे झटिति चित्तया त्वया लीयसे झटिति चित्तया त्वया कुम्भुरश्मि वपुषात्र भूयते। शम्भुरश्मिवपुषात्र भूयते। ये शंभुरश्मि किम तम स्वशक्ति चक्र विभव प्रभवम नुमः। स्वशक्ति चक्र विभव प्रभवः यस्य ताः भवन्ति रश्मयः। शून्यमम्ब गगनं हि या महत्या महत् तत्र अ, सर्वव्यापकत्वात् शून्य यद् गगनं भवति चिदाकाशः तत्र स्पन्दबीजमनिकेतमीयुषि। तत्र शून्ये गगने स्पन्दबीजं तत्र आधुनिकैः अपि एवं स्वीकृतं यत् शून्याकारे गोलके क्वचित् स्पन्दनं भवति। यतोहि शून्यं तु बौद्धादिवत् जडं न भवति। शून्यस्य चिदात्मकत्वत्ताहि अस्माभिः चिदंबर इति उच्यते। चिदाकाशः तस्मिन् चिदाकाशे स्पन्दबीजम् अनिकेतमीयुषि। स्पन्द इच्छाशक्तिरूपस्य बीजम् अनिकेतम् अर्थात स्वाधिष्ठान रहितं गगनम्। अनिकेतम् निराधारम् अत्र निरावरणं तत्र अत्र तेषामेव पर्यायत्वेन अनिकेतं मीयुषि। अस्वरं भवति सावरणं तद्भवति सनिकेतं। सस्वरं भवति सावरणं तद्भवति सनिकेतं। और अस्वरं भवति निर्निकेत। तो स्पंद बीजम अनिकेतम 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 ईयुषि अनिकेतम प्रति गच्छति गच्छन् गच्छन्ति गच्छन्ति भवति झटिति चित्तया लीयते। चित् चिति रूपम आसाद्य चिन्मय रूपम झटिति इत्यनि निमिषत् हा एकस्मिन् एव क्षणे तत्र कालाति कालात् कालादीनां तत्र कालक्षणस्य तत्र किं भवति अधिकरणं ज्ञानाधिकरणं कालक्षणस्य न भवति। अतएव झटिति एकस्मिन्नेव क्षणे त्वया चित्तया त्वं चित्तया लीयसे त्वया शंभुरश्मि वपुषा अत्र भूयते। शंभुरश्मि तत्र पुनः शंभुरश्मि शंभोः स्वशक्तिचक्र विभवं शंभोः स्वशक्तिचक्र विभवः शंभुर्यथा भवति तथा त्वं शिवेन शंभुना ऐक्यं प्राप्नोति। ऐक्यं शंभुना अविनाभावं प्राप्नोति। अनेन तदा शिवशक्त्योः सामरस्यं सूच्यते। अर्थात् शंभुः भवति स्वप्रकाशात्मा संवित् तस्य प्रकाशरश्मयः भवन्ति शक्तिः प्रकाशरश्म्याकारतां देवी तदानीं प्राप्नोति। साम्प्रतं शमपूर्णे शिवस्वरूपे चित्पयोराशौ शिवाश्रिताः शक्तिः परिणामभूतं यज्ञानम्। अत्र पुरा यद्लिखितं शिव समा आश्रय शक्तिरधितिष्ठसि ईश्वरे। तो शिवे ईश्वरे कथम अधितिष्ठसि रश्मि शंभुरश्मि वपुषा। शैव रश्मीनां प्रकाशरश्मीनां शरीरेण तत्र आच्छाद्यते निज प्रवेक निचुलित मणिवत्। निज प्रभा निचुलित मणिप्रवेकवत्। यथा मणिः स्वप्रभा रश्मिभिः निचुलितं भवति एवमेव विमर्शरश्मिभिः निचुलितः आवृतः प्रावृतः शिवः विराजते। साम्प्रतं समपूर्णे शिवरूपे शिवस्वरूपे चित्पयोराशौ शिवास्यतायाः शक्तेः परिणामभूतं यद्ज्ञानं तद् उत्पादविनाशशीलत्वेन अनवस्थितत्वात् लहरी इत्यागमिकैः उच्यते। ये लहरी यत् पदम् आगच्छति आनंदलहरी और सौंदर्य लहरी, ये लहरी पदं कुतस्मात् प्राप्यते? लहर्यः रश्मयः ऊर्मयः ऊर्मयः यदा उत्पद्यन्ते विनश्यन्ते और पुनः किंचित कालं यावत् कंचित कालं यावत् स्थित्वा ऊर्मयः लहर्यः सन्ति तदनन्तरं तच्चित्पयो निधौ प्रविलीयन्ते। एवं अवस्थितत्वात् लहरी इति आगमे
राशिलंबिरहरि त्वमुच्यसे। यस्तु शिव सामरस्य मापन्न शक्तिर्विमर्शाख्य आद्यो विकारः सर्गानुकूलः यच्च क्रमा पर्यायस्य सर्गानुकूलं सर्ग अनल्पत्वेन मूर्तिशतं तच्च यच्च सर्ग ध्वंसानुकूलं मूर्तिशतं तद ऊर्ध्वमण्डलापदेन तैः उच्यते क्रमध्वंसयोरूर्ध्वं स्थितित्वादित्याग स्थितत्वात् इति आगमप्रसिद्धम् अर्थजातं मातृश्रुतिमुखेन व्यञ्जयते। ज्ञानमम्बशमपूर्णचित्पयो ज्ञानमम्बशमपूर्णचित्पयो राशिलंबिलहरी त्वमुच्यसे। राशिलंबिलहरि त्वमुच्यसे। तद्विमर्श तदुपाश्रितक्रम तद्विमर्श तदुपाश्रितक्रमा हंसमूर्तिशतमूर्धमण्डला हंसमूर्तिशतमूर्ध्वमण्डला समपूर्ण सम शांत पौर्णमासी शशधर इव यः प्रस्फुरन् निस्तरङ्गे शिवाम्बुनिधौ प्रकाशाम्बुनिधौ ज्ञप्तिमात्रे समुद्रे यद् राशिलंबी पयोराशिभ्यः या लहर्यः उच्यन्ते तत्र सस्पन्दः भवति निस्तरङ्गः भवति शिवः तस्मिन् सुशिक्षोन्मेषादिलहर्यः ज्ञान स्वातंत्र्य शक्ति सबलितस्य यद् ज्ञानेच्छा चित्त परा इत्यादि रूपेण लहर्यः भवन्ति लहर नाम तरंगाः तो तरंगायमाना चित् शिवचित्पयोनिधेः तरंगभूताः भवति त्वमुच्यसि लहरी त्वमुच्यसि। तद्विमर्श तदुपाश्रितक्रम शिवविमर्श तस्य क्रमम् आसाद्य ध्वंसमूर्ति शतमूर्धमण्डला तत्र शतमूर्तयः मूर्तिध्वंसमूर्तिः अर्थात मूर्ति शतम सर्गध्वंसानुकूलं शत इति शतशः इति मन्ये मूर्ति शत इति क्वचित् शत इति अनन्ति अर्थे अपि भवति शतशः बहुविधाः मूर्तिम् आसाद्य क्रमध्वंसमूर्तिशतम् आसाद्य यद्वा शतमूर्तयः शताधिका मूर्तयः सृष्टिस्थिति लय इत्यादि हेतुभूता शताधिका मूर्तयः भवन्ति। शतमूर्तयः सृष्टि सर्गानुकूला शतमूर्तयः ध्वंसानुकूला और शतमूर्तयः ध्वंसयो क्रमध्वंसयोरूर्ध्वं स्थितिक्रमे शतमूर्तयः एवं बहुविधां मूर्तिम् आसाद्य तद्विमर्श तदुपाश्रितक्रमः ध्वंसमूर्तिशतम् ऊर्ध्वमण्डला ऊर्ध्वम् एतेषां सृष्टिस्थितिलय इत्यादिभ्यः उपरि येषां यस्याः मण्डलं तादृशी भवति ऊर्ध्वमण्डला भवति उच्यसे। अस्य व्याख्यानं श्वः विचारयिष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद स्वात्म परमार्थावासिने।